హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఆంధ్ర పిల్ల. నా పేరు లావణ్య అండి. ఈరోజు నేను మీకు మా పాకాలలో ఆంజనేయ స్వామి దేవాలయంలో దేవీ నవరాత్రుల పూజలు జరుగుతున్నాయండి. ఈరోజు మొదటి రోజు. సో మా పాకాలలో ఎలా జరిగాయో నేను మీ అందరికీ చూపించాలనుకుంటున్నానండి. ఇక్కడ అమ్మవారికి అభిషేకంతో మొదలుపెట్టి తరువాత అమ్మవారికి పూజ చేసిన తర్వాత హోమం జరుగుతుందండి. తరువాత సాయంకాలం గోమాతకు పూజ జరిగి కుంకుమార్చన అనేది చేస్తున్నారు. చాలా అంటే చాలా బాగా జరుగుతున్నాయండి. ఎవరికైతే పాకల్లో ఉన్న వాళ్ళకి తెలియట్లేదు, ఖచ్చితంగా మీరు ఒకసారి వచ్చి అమ్మవారిని దర్శించుకోండి. నాకైతే చాలా నచ్చింది. మీకందరికి కూడా నేను ఈ వీడియోని షేర్ చేస్తున్నానండి. మీరందరూ ఈ వీడియోని స్కిప్ చేయకుండా చూస్తారని అనుకుంటున్నానండి. మీ అందరికి కూడా అమ్మవారి బ్లెస్సింగ్స్ ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. వీడియో చూసిన తర్వాత లైక్ చేయడం మాత్రం మర్చిపోకండి. नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय जगन्नाथाय पुराणाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः. सस्मिञ्जराय श्रीमते सतताविने क्षेत्राणां पतये नमो नमः. सूताय हञ्जाय वनानां पतये नमो नमो लोहिताजस्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय रक्षाणां पतये नमो नमो भुवन्तदेवारुवस्कृतायुषधीनां पतये नमो नमः. उच्चैर्घोषायाक्रन्दजते भक्तीनां पतये नमो नमः. कृत्स्नवीताय धावते सत्वरां पतये नमः. समस्सहमानाय व्याजनां व्याजिनीनां पतये नमो नमः. कृत्साय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिणक्षुधिमणितस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेदवे परिचराजारण्यानां पतये नमो नमस्कृताविभ्यो जिघापुंसभ्यो नतां पतये नमो नमो सिमभ्यो नक्तञ्चरभ्यः प्रकृन्तानां पतये नमो नमो ईषणे गिरिचराजकुलञ्चानां पतये नमो नमः. इषुभ्यो धन्वादिभ्यश्च वो नमो नमः. आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः. आदिच्छद्भ्यो हिडुभ्यश्च वो नमो नमोऽस्यभ्यो विद्युद्भ्यश्च वो नमो नमः. आसीनेभ्यश्च जानेभ्यश्च वो नमो नमः. स्वभद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः. सभाभ्यः सभापतिभ्यश्च वो नमो नमो. अश्वेभ्योऽष्टपदिभ्यश्च वो नमः. नमः आप्याधिनीभ्यो विचिध्यन्तीभ्यश्च वो नमो नमः. गणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमः. गृत्सेभ्यो गृत्सपदिभ्यश्च वो नमो नमो. प्रातेभ्यो प्रातपदिभ्यश्च वो नमो नमो. गणेभ्यो गणपतिभ्यश्च वो नमो नमो. विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो. महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो. रथिभ्यो रथेभ्यश्च वो नमो नमो. रथेभ्यो रथपतिभ्यश्च वो नमो नमः. सेनाभ्यः सेनानिभ्यश्च वो नमो नमः. क्षत्रुभ्यः सङ्गहेतुभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः. कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः. पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः. निषुभ्यो धन्वकृभ्यश्च वो नमो नमो. मृगजुभ्यश्मनिभ्यश्च वो नमो नमः. श्वभ्यष्टपदिभ्यश्च वो नमः. नमो भवाय च रुद्राय च नमः. शर्वाय च पशुपतये च नमो. नीलग्रीवाय च श्रीकण्ठाय च नमः. कवर्तिने च द्युक्तकेशाय च नमः. सहस्राक्षाय च शतधन्वने च नमो. गिरिशाय च शिवविष्टाय च नमो. नीढष्टमाय चेशमते च नमो. ह्रस्वाय च वामनाय च नमो. बृहते च वर्षीयसे च नमो. वृद्धाय च संवृद्धने च नमो. अग्रिजाय च प्रथमाय च नमः. आशते चाधिराय च नमः. शीघ्रियाय च शीभ्याय च नमः. ऊर्ण्याय च वस्पुण्याय च नमः. स्रोतस्याय च दीप्याय च नमो. ज्येष्ठाय च कनिष्ठाय च नमः. पूर्वजाय च वरजाय च नमो. मध्यमाय च पगर्भाय च नमो. घट्याय च बुद्धिजाय च नमः.
क्षीणाय च शुरधाय च नमः शूराय च वभिन्धते च नमो ब्रह्मणे च वरूधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रीमते च सुधन्वने च नमस्कृत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः सूत्याय च सदस्याय च नमो नात्याय च वैषन्ताय च नमः कूप्याय च वट्याय च नमो वश्याय च वश्याय च नमो विद्याय च विद्युत्याय च नमः ईद्रियाय च दत्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च हरों हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीकसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मधोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पाद्याय च वाद्याय च नमः प्रतरणाय च उत्तरणाय च नमः आदाद्याय च लाद्याय च नमः शिष्याय च भेम्याय च नमः सिगत्याय च प्रभात्याय च नमः इरण्याय च प्रवत्याय च नमः गोष्ठ्याय च गुह्याय च नमस्तव्याय च गेह्याय च नमः काव्याय च नमपरेष्ठाय च नमो प्रदय्याय च निवेश्याय च नमः पारुंसव्याय च रजस्याय च नमः शिष्याय च हरित्याय च नमो लोप्याय चोलभ्याय च नमः ऊर्जाय च सूर्याय च नमः पर्याय च नमः च नमः पौरमानाय च विघ्नते च नमः आक्षिरते च अक्षिरते च नमो हृदयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिहतेभ्यो नमः आमीवत्केभ्यः त्रावे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माधेर्माधोमोषा किञ्चनामत् यादेन श्रीतावनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तजानो मृडजीवसेने इमां रुद्राय तपसे कवर्तिनीः क्षरद्वीराय प्रभरामहे मतिं यथा नश्यमसत्यपदे चतुष्पदे विश्वं पुष्पं ग्रामे अस्मिन् ननातुरं मृडानो रुद्रोदनो मजस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्जयोश्चमनुदायते पितादतश्यामतमरुद्रप्रणीतौ मानो महान्तमुतमानो अर्धकर्माणमुक्षन्तमुतमानमुक्षितं मानो मधीः पितरं मोदमातरं प्रजामानस्तनुगो रुद्ररीरिषः मानस्तोकेतनदेवान आयुषमानो गोषमानो अश्वेषरीरिषः वीरान्मानो रुद्रभामितो मधीरः विष्णन्तो नमसा विधेमते आरात्ते गोघ्नपुतपूरुषग्धे क्षयद्वीराय नमस्मेते अस्तु रक्षाजनो अधिजदेव प्रोक्ष्यधाजनः शर्म यच्छद्विमर्हाः स्तुहिष्ठुदग्रस्तदग्यमानमृगन्नभीममुपहत्वमुग्रम् मृडादिरित्ते रुद्रस्तवानो अण्यन्ते अस्मन्निवपन्तुसेनाः परिणो रुद्रस्य हेतिर्वृणत्तु परित्तेषस्य दुर्मतिरखादोः अवस्थिरा मघवध्यस्तनुष्कमीध्वस्तोकाजतनजाय मृडजा मेढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आजधन्निधाय कृत्तिं वसाननाचरपिनाकं बिभ्रदामहि विकिरदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुंहे तजोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तमहेतजः तासामीशानो भगवः पराचीना मुखाब्धि सहस्राणि सहस्रजो ये रुद्रा अधिभूम्याः तेषां सहस्रजो जने मधन्वानि तन्मसि अस्मिन्महत्यर्णवेन्तरिक्षे भवा अधि नीलग्रीवाश्चिदिकण्ठाः शर्वा अधक्षमाचराः नीलग्रीवाश्चिदिकण्ठादिवरुद्रा उपश्चिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये धूतानामधिपतयो विशिखासः कवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु विपदो जनान् ये पथाम् अधिरक्षर ऐलमृदा जग्विधः ये तीर्थानि प्रचरन्ति सुतावन्तो निशङ्किनः
य एतावन्तश्च भूयाहंसश्च सहस्रयोजने वदन्वहनि तन्मसि नमो रुद्रेभ्यो दे पृथिव्याङ्गेऽन्तरिक्षे ये दिविजेषामन्नं पादो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिण दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो वृणजन्तु तेजं विष्णो यश्च नो देष्टितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् रुद्राङ्गतिमबन्धनान् मृत्योर्मुक्षीयमामृतात् जो रुद्रो अग्नौ जो अप्सुयमोषधीषु जो रुद्रो विश्वा उपनादिवेश तस्मै रुद्राय नमो अस्तु तमुष्टुभिजस्त्रिषुसुधन्वावर्धन्तु वाङ्गिरः जुम्नैर्वादेभिरागतम् वाजश्च मे प्रसवश्च मे प्रगतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्मरश्च मे श्लोकश्च मे श्रुतिश्च मे ज्योतिश्च मे सुभश्च मे प्राणश्च मे मानश्च मे ज्ञानश्च मे सुश्च मे चित्तं च धीतिश्च मे क्रतुश्च मे स्मरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुभश्च मे प्राणश्च मे मानश्च मे ज्ञानश्च मे सुश्च मे चित्तं च आधीनं च मे वाक्च मे मनश्च मे चित्तश्च मे श्रोत्रं च मे दक्षश्च मे बलं च ओजश्च मे सहश्च आयुश्च मे जरागम आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे ज्ञान च मे स्थान च मे शरीरान च मे ज्येष्ठ्यं च आधिपत्यं च मे मन्यश्च मे भावश्च मे वश्च मे मुखश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वष्मा च मे द्राघुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे दिशिश्च मे क्रीडा च मे मोदश्च मे जानं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे विकृतं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च अद्धं च अद्धिश्च मे कृतं च मे कृतिश्च मे मदिश्च मे समदिश्च मे शञ्च मे मजश्च मे विदं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे जन्ता च मे धन्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे शीलं च मे रजश्च मरदं च मे पुरं च मे अजक्ष्मं च मे नामजं च मे जीवानुश्च मे दीर्घायुत्वं च मे अवित्रं च मे भजं च मे सुखं च मे शिखरं च मे सूषा च मे सुदिनं च मे ऊर्च मे सुसुता च मे पदश्च मे औद्भित्यं च मे रजश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूजश्च मे पूर्णश्च మీ मे అందరికీ ఈ వీడియో నచ్చిందనే అనుకుంటున్నానండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ.